चतुर्थः कैवल्यपादः जन्मौषधिमन्त्रतपः समाधिजासिद्धयः जात्यन्तरपरिणामः प्रकृत्या पूरात् निमित्तमप्रयोजकं प्रकृतीनां वरणभेदस्तु ततः क्षेत्रिकवत् निर्माणचित्तान्यस्मितामात्रात् प्रवृत्तिभेदे प्रयोजकञ्चित् शुक्लकृष्णै योगिनस्त्रिविधमितरेषां ततस्तद्विपाकानुगुणानामेवाभिर्व्यक्तर्वासनानां जातिदेशकालव्यवहितानामप्यानन्तर्यं स्मृतिसंस्कारयोरेकरूपत्वात् तासामनादित्वञ्चाशिषो नित्य ङ्गृहीतत्वादेषामभावे तदभावः अतीतानागतं स्वरूपतोऽस्त्यद्वभेदार्माणाम् ते व्यक्तसूक्ष्मागुणात्मानः परिणामैकत्वाद्वस्तु तत्त्वं वस्तु सां ये चित्तभेदात्तयोर्विभक्तः पन्थाः न चैकचित्ततन्त्रं वस्तु तदप्रमाणकं तदा किं स्यात् तदुपरागापेक्षित्वाच्चित्तस्य वस्तु ज्ञाताज्ञातं सदा ज्ञाताश्चित्तवृत्तयस्तत्प्रभोः पुरुषस्यापरिणामित्वात् न तत् स्वभासन्दृश्यत्वात् एकसमये चोभयानवधार ृश्ये बुद्धिबुद्धेरतिप्रसङ्गस्मृतिशङ्करश्चितेरतिप्रसङ्क्रमायास्तदाकारापत्तौ स्वबुद्धिसंवेदनं द्रष्टृदृश्यपरक्तञ्चित्तं सर्वार्थं तदसङ्ख्येयवासनाभिश्चित्रमपि परार्थं संहत्यकारित्वात् विशेषदर्शिन विनिवृत्तिः तदा विवेकनिम्नङ्कैवल्यप्राग्भारञ्चित्तं तच्छिद्रेषु प्रत्ययान्तराणि संस्कारेभ्यः हानमेषां क्लेशवदुक्तं प्रसङ्ख्यानेऽप्यकुसीदस्य सर्वथा विवेकख्यातेर्धर्ममेघः समाधिः यतः क्लेश कर्म निवृत्ति ही तदा सर्वावरणमलापेत ज्ञान सेनंत्याज्ञेयल्प ततः कृता परिणाम क्रम सप्तिर्गुणा क्षण प्रतिगी परिणाम पराग्राह्य सभः कैवल्यं यम स्वरूप प्रतुष्टा वाचित शक्ति रीति इति पातंजलि योगसूत्रेषु चतुर्थः कैव